सर्वेभ्यः नमस्काराः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा। कुर्वे सेवाञ्च कायेन, वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। येनाक्षरसमाम्नाजमधिगम्यमहेश्वरात्, कृत्स्नव्याकरणं प्रोक्तं तस्मै वाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः, तमश्चाज्ञानजं विघ्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं, पाणिनिं सूत्रकारश्च प्रणतो विमुनित्रयम्। We'll first revise the previous sutras. Those who would like to chant and raise. Janaki Rajaram begin. नमस्कारः। Practice from 100 Sutra. सुयजोन्वणिप जीर्यते रत्रन्न छन्दसि लिटः कानज्वा वसुश्च भाषायां सदवसश्रुवः उपेयिवाननाश्वाननूचानश्च लुङ् अनद्यतने लङ् अभिज्ञावचने ऋट् न यदि विभाषा साकाङ्क्षे परोक्षे लिट् हशश्वतोर्लङ् च प्रश्ने चासन्नकाले लट्स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने नन्वोर्भाषा। धन्यवादः। अस्तु अनुराधा भगिनी। नमस्कार आचार्य। कुत्र 120 121 नन्वोर्विभाषा पुरी लुङ् चास्मे वर्तमाने लट् लट् शत्रुशान चाव प्रथमा समानाधिकरणे संबोधने च लटशत्रुशान चाव प्रथमा लटशत्रुशान चाव प्रथमा समानाधिकरणे। पुनः एकवारं पठामि। लटशत्रुशान चाव प्रथमा समानाधिकरणे संबोधने च लक्षणहेत्वोः क्रियायाः तौ सत् ऊञ्यजोः शानन् ताच्छील्यवयो वचन शक्तिषु चानश् इंधार्यो शत्रुकृच्छ्रिणी द्विषो मित्रे कृच्छ्रिणी not शत्रु शत्रकृच्छ्रिणी द्विषो मित्रे सुयो यज्ञ संयोगे अर्हः प्रशंसायाम् आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु तृन् अलङ्कृय निराङ्कृय प्रयोजनोत्पचोत्पतोन् प्रजनोत्पचोत्पतोन् मदरुच्च पत्रपवृतु सहचर इष्णुच् नेश्छन्दसि भुवश्च ग्लाजिस्थश्चक्स्नुः त्रसि गृधि धृषि क्षिपेक्नुः। धन्यवादः। वेंकटरामन् महोदय। नमस्कारः महोदय। नमस्काराः। त्रिसि गृधि दृशि क्षिपेः नुः समित्यष्टाभ्यो गिनुन् संप्रचानु रुदाङ्ग्य
माङ्ग्यस परिसृ संसृजु परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुख दुष द्विष द्रुह दुह युजो क्रीड विवच त्यज रज युजा भजाति क्रीड युजा क्रीड विविच त्यज रज भजाति चरा पचरा मुषाभ्या हनश वौ कश लस कत्थ स्रम्भः अपेच लशः प्रेलप श्रु ध्रु मथ वद वसः निंद हिंस क्लिश खाद विनाशा परिक्षिप परिरट परिवारि व्याभाषा शून्यो भुज देवी देवी कृशोश्चोपासर्गे आसर्गे चलन शब्दार्थ चलन शब्दार्थ कर्म काद्युच्च अनुदातेष्व फलादेहे जू संक्रम्य दंद्रम्य श्रु गृदि ज्वल शुच लश पद पदः क्रुद मंडोर्थेभ्यश्च मंडार्थेभ्यश्च क्रुद मंडार्थेभ्यश्च न यः सूरदीप दीक्षिष लश पद पद स्थाभू वृष हन कम गम शुभ्य पुकंज जल्प भिक्ष कुट्ट कुट्ट लुंट भृंग शाकन प्रजोरिनिः मृग शाकन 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 इति न समीचीनं जल्प भिक्ष कुट्ट लुंट भृंग शाकन मृग प्रजोरिनिः शाकन bring shakan बृंगः see there is a visarga also बृंगः शाकन बृंगः शाकन okay bringah shakan बृंगः शाकन महोदय bring shakan dana shakan correct बृंगा visarga sha so that visarga will become sha so it will become bृंगः शाकन bring shakan प्रजोरिनिः जीद्रूक्षि विश्रीन् वमा व्यताभ्यम परिभू प्रसृभ्यश्च स्पृहि गृहि पति दीय निद्रा तंद्रा श्रद्धाभ्य आलुच दो दा देट सी शद सदोरुहु श्रु गस्पद गस्यद क्रमश क्रमच मरच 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 श्रु गस्पद गस्यद मरच धन्यवाद नेक्स्ट सोनिया भक्ति नमस्कारः नमस्कारः भञ्चभासमिदो घुरच विधिभिधि छिदेः घुरच इन्नश्चि सर्तिभ्यः क्वरप् गत्वरश्च जागुरुकः यजजपदशान्यनः नमिकम्पि स्म्याजसकमहिंसदीपोरः सनाशंसभिक्ष उः विन्दुरिच्छुः क्याच्छन्दसि आदृगमहनजनः किक्किनौलिच्च स्वपितृशोर्नजिं सृवन्द्योरारुः भियः क्लुकनौ स्तेश भक्त असो Sonia, you can.
भियः कृक्लुकनौ स्थेषभासपीसकशो भरत् यश्च देशभास पीस पीस इति न स्थेषभासपिसकसो भरत् यश्च यनः ब्राजभासधूर्विद्युतोर्जिपृजुगाग्रावस्तुवः विप् अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः विप्रसंभ्यो द्वसंज्ञायां धः कर्मनिष्ठम् अलम् अलम् चित्रा श्रीकान्त भगिनी नमस्कारः महोदय। दाम्नीश सुयुयुजत् दाम्नीशस युयुजस्तुतुदसिसि च मिह पतदशनः करणे हलसूकरयोः पुवः सूकन सहचर इत्रः पुवः संज्ञायाम् कर्तरि चर्षि देवतयोः नीतः कः मतिबुद्धिपूजार्तेभ्यश्च कर्मणि दिवापूः सर्वसत्सु बहुलमन्येष्वपि नन्वोऽश्रमिति भञ्जभासदः कर्मण्यष्टौ इति पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः। You can tell from 101. You can continue again because अन्येष्वपि इत्यत्र किल महोदय? correct. अन्येष्वपि दृश्यते निष्ठा सुयजोर्न्वनिप् जीर्यते रतृन् छन्दसि लिटः कानज्वा क्वसुश्च भाषायां सदवसश्रुवः उपेयिवाननाश्वाननूचानश्च लुङ् अनद्यतने लङ् अभिज्ञावचने लृट् न यदि विभाषा साकाङ्क्षे परोक्षे लिट् हशस्वतोर्लङ् च प्रश्ने चासन्नकाले लट्स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने नन्वोर्विभाषा पुरिलुङ् चास्मे वर्तमाने अलम् धन्यवादः। नेक्स्ट उमामेश्वर नमस्ते महोदय, श्रूयते वा? आं श्रूयते। नमस्ते। ओम श्री गुरुभ्यो नमः। नन्वोर्विभाषा पुरिलिञ्चास्मे वर्तमाने लटः शत्रुशानचा वप्रथमाश्रमानाधिकरणे संबोधने च लक्षणहेतोः क्रियायाः तौ सत् पूज्यसोऽस्यानन ताच्छील्यवयोवचनशक्तिशुच्चानस इन्धार्योः शत्रुकृच्छिणि दिशो मित्रे सुयो यज्ञ संयोगे अर्हः प्रशंसायाम् आक्तेस्तच्छील तत्तन्म तत्साधुकारिषु तृन् अलङ्क्री निराक्री प्रजनोत्पनोन्मदग वृक्षपत्र मृदु सहजर विष्णुच नेच्छन्दसि भुवस्य लाजिस्तच्छक्ष्णुः त्रसिघ्रुदिदृशिक्षिपेक्ष्णुः समित्यष्टाभ्योऽभिनन् महोदय अलम् धन्यवाद महोदय। सुजाता भगिनी। नमस्ते महोदय। नमस्ते। कुतः द्विचत्वारिंशदधिकशततमात् सूत्रात्। ओके। सम्प्रचानुरुधान्यमाङ्ग्यसपरिस्रसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुषद्विषद्रुह दुह युजाक्रीड विविचत्यजर जभ जातिचरापचरामुषाभ्याः हनश्च वौकशलसकथ स्रम्भः अपेचलशः
प्रेलपसृद्रुमस्तव वदवसः पुनः निन्दहिंसक्लिश पुनः प्रेलपस्रद्रुमस्तवदवसः सृद्रु लपसृ लपसृ सृद्रुमथ प्रेलपस्रद्रु वदवस सृद्रु प्रेलपसृद्रुम लपसृ इति मास्तु लपसृ लपसृद्रु ओके प्रेलपसृद्रुमथवदवसः निन्दहिंसक्लिशखादविनाशपरिक्षिपपरिरटपरिवादिभ्या भाषासूयोमुयि देवि कृशोश्चोपसर्गे चलनशब्दार्थदकर्मकाद्य च अनुदाते तश्च हलादेः जुचक्रम्यदन्द्रम्य जुचङ्क्रम्य सृगृद्दिज्वलशुचलशपथपदः क्रुधमण्डार्थेभ्यश्च नयः सूददीपदीक्षश्च लशपथपदस्था भूवृषहनकमगमश्रु गमश्रुभ्य उकै लशपथपदस्था भूवृषहनकमगमश्रुभ्य उकै जल्पभिक्षकुट्टलुण्टव्रङश्चाकन प्रजोरिनिः जीदृक्षि वृश्रीन्माव्यथाभ्यमपरिभ्रूप्रसूभ्यश्च स्पृहि गृहिपतिदयिनिद्रातन्द्राश्रद्धाभ्य आलुच दाधेट्सिषदसदोरुः सृगस्यदक्मरच भञ्जभासमिदोघुरच धन्यवाद. Anyone else would like to chant? Kindly raise your hand. Subbulakshmi. नमस्कारः आचार्य अहं 140 तः पठामि वा अस्तु 140 वा अस्तु वदतु त्रसि गृद्धि दृशि क्षिपेः क्नुः शमित्यष्टाभ्यो घिनुन् सम्पृचानुरुधां यमाङ् यस परिसृ संसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुष द्विष द्रुह दुह युजा क्रीड विविचत्य जर जभजाति चरापचरामुषाभ्याहनश्च कत्थस्रम्भः अपेचलशः प्रेलपसृद्रिमथ वदवसः निन्दहिंसक्लिश खाद विनाश परिक्षिप परिरट परिवादिव्या भाषासूयोमुन देवि कृशोश्चोपसर्गे चलनशब्दार्था कर्मकाद्युच् अनुदात्ते तश्च फलादेः जूचङ्क्रम्यदन्द्र एकनिमिषं जूचङ्क्रम्यदन्द्रम्य सृगृधिज्वल शुचलशपथपदः क्रुधमण्डार्थेभ्यश्च नयः सूददीपदीक्षश्च लशपथपदस्था भूवृषहनकमगमश्रूभ्य उकै जल्पभिक्षकुट्ट लुण्ठ वृङ्गः शाकन् प्रजोरिनिः जीदृक्षि क्षम्यतां जीदृक्षि विश्रीन्वमाव्यथा अपरिभू नास्ति वा महोदय सम्यक् एव जीदृक्षि विश्रेण्वमाव्यथाभ्यमपरि भूप्रसूभ्यश्च
स्पृहि गृहि पति दयि निद्रा तन्द्रा श्रद्धाभ्य आलुच दाधेट् सिषद सदोरुः सृघस्यदः मरच भञ्जभासमिदो घुरच विधिभिति अलमलम धन्यवादः महोदय। गीता हरि ओम् महोदय। अहं हरे गतवर्गे 100 पर्यन्तम् उक्तवती, तदनन्तरं वदामि वा? अवश्यम्। धन्यवादः महोदय। श्रीगुरुभ्यो नमः। अन्येष्वपि दृश्यते निष्ठा सुयजोङ्विनिम्प सम्यक् वा? सुयजोङ्विरिप सुयजोर् ङनिप् ङनिप् सुयजोर्ङ्वनिप सम्यक् जीर्यतेरतृन् छन्दसि लिट् लिटः कानज्वा क्वसुश्च भाषायां सदवसश्रुवः उपेयिवाननाश्वाननचानश्च किञ्चित् उपरि करोतु कृपया महोदय। यस्, थैंक यू। लुङ् अनध्यतने लङ् अभिज्ञावचने लृट् न यदि विभाषा साकाङ्क्षे परोक्षे लिट् हश्रश्वतोर्लङ् च प्रश्ने चासन्नकाले लट्स्मे ननौ पृष्ठ प्रतिवचने नन्वोर्विभाषा पुरी लुङ् चास्मि अलम्। धन्यवादः महोदय। सम्पूर्णम्। महोदय नमस्कारः महोदय। बञ्जभासमितो घृच् विधि छेदेहे कुरच् हिन्नशी जसर्तिभ्यः क्वरप् गत्वरश्च जागरूकः यज्जपतशां यञः नमिकं पिस्मिभ्य जसक महिंसदोपोरः सनाशंस भिक्षुः विन्दुरिचुः क्या छन्दसि आद्रुकमहनजनः किकीनो लिट् च स्वपि त्रिशोर् नजिङ् श्रुवन्दोरारुः बिय कृक्लूकणौ स्तेताभासपि सकसो वरच् यश्च यङ विद्युतोर्जि बृज्रु ग्रावस्त्व क्विप् अन्येभ्योऽपि दृश्यते भुवः संज्ञान् अन्तरयोः विप्रसंभ्यो निवसंज्ञानां दखर्मनिष्ठन् दाम्नि शस युयुजस्तु दुद सिसि चमिह पदत शनः करणे हल सुकरयोगो sorry महोदय हल सुक्रयोगो पुवः अर्तिलूधु सुखन सहचर इत्रः पुव संज्ञायां कर्तरी चर्शिषे श्रीदेवतयोः अति इक्तः नीतः इक्तः मति बुद्धि पूजा तेभ्यश्च कर्मणि देवा सर्वसत्सु बहुलम् अन्येष्वपि नन्वोः शमिति
पञ्चभास तत्कर्मणि अष्टौ इति पाणिनीय सूत्रपाठे तृतीयाध्याये द्वितीयपादः। धन्यवादः अस्तु महोदय। धन्यवादः. Okay, then we can go to the third pada chanting. Devrata. Yes, Devrata. Mahodaya. Have From where, memorized? Mahodaya? No, Mahodaya, still near 40. First pada completed. Yes, Mahodaya. How much do you memorize every week? Every day around 20, Mahodaya. But then you are too slow then. I had a little break in the between, Mahodaya. I was not feeling well. Even the 8th adhyaya you didn't memorize last 3 or 2 padas, right? Yes, Mahodaya. Practice those. When we Okay, are Mahodaya. having the assessment, you can clear that also. Okay, Mahodaya. So, which sutra would you like to tell in this? I would like to start from the first. We can start. अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः कर्मण्यन् वावामश्च आतोऽनुपसर्गेकः सुपिस्थः धुन्दशोकयोः परिजापनुदोः प्रेदाज्ञः समिख्यः गापोष्ठक हरतेरनुद्यमेन च वयसि च Ekam. Ga poshtak. There is no mahapranam there. Tak. Ta. Okay, Mahodaya. Then harater गापोष्ठक anutyamanech. Harater anutyamanech. Okay, Mahodaya. गापोष्टक हरतेरनुद्यमने च वयसि च आङिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोऽग्रेषु सर्तेः पूर्वे कर्तरि कृण्यो हेतुताच्छील्यानुलोम्येषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादिबहुनादिन् बहुनान्दिकि किं लिपि Bahunandi kin lipi. बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संज्ञा जङ्घा बाह्वर्यतद्धनुरुषो Bahvaharyat बाह्वर्यतद्धनुरुषो Dhanurarushu. धनुररुषो पुनः पूर्णं सूत्रं वदतु. अस्तु महोदय. दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं भास्कारान्तानन्तादि बहुनान्दी किं लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संज्ञा जङ्घा बाह्वर्हर्य तद्धनुरुषो क्षेत्र संख्या जङ्घा बाह्वहर्यत् तकारद्वयमस्ति. There are 2 takaras. अस्तु महोदय. बाह्वहर्यत् तद्धनुरुषो तद्धनुररुषो. अस्तु महोदय. दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संज्ञा जङ्घा बाह्वर्हर्यत् तद्धनुरुषो. पुनः सम्यक् नोक्तं. तत्र आदौ बहुनान्दी दीर्घः किं लिपि बलि भक्ति कर्तृ चित्र
क्षेत्रसङ्ख्या जङ्घा बाह्वहर्यत् बाह्वहर्यत् you are telling बाह्वहर्यत् it is बाह्वहर्यत् अस्तु महोदय पुनः पूर्णं सूत्रं वदतु अस्तु महोदय दिवा विभा निशा प्रभा भास्करन्तानन्तादि बहुनान्दी किं लिपि लिपि बलिभक्ति कर्तृचित्र क्षेत्र संज्ञा जङ्घा बाह्वहर्यत्तद्धनुररुषु इतोपि दोषद्वयमस्ति अत्र भास्करान्त रन्त इति नास्ति पुनश्च क्षेत्र संख्या संज्ञा इति श्रूयते संख्या अस्तु महोदय पुनः वदतु अस्तु महोदय दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु सम्यक् अतिसम्यक् अस्तु धन्यवादः महोदय धन्यवादः मुक्तिलक्ष्मी भगिनी नमस्कारः नमस्कारः 21तः वदामि वा भवती पूर्णं कण्ठस्थीकृतवती वा 140 कण्ठस्थीकृतवती किन्तु तत्र एव स्थगितम् अभवत् अस्तु तर्हि 141 तः वदतु सकृत अभ्यासः शमित्यष्टाभ्यो घिनुन् संपृचानुरुधाङ्ग्यमाङ्ग्यस संसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुषद्विषद्रुह दुह युजा क्रीड विविच त्यज रज भज विविच त्यज रज भजाति चरापचरामुषाभ्याहनश्च वौ कशलस कत्थस्रम्भः अपेच लशः प्रेलपसृद्रुमथ वदवसः निन्दहिंस क्लिशखाद विनाश परिक्षिप परिरट परिवादिव्याभाष सुयो देवि कृशोश्चोपसर्गे चलनशब्दार्थाद कर्मकाद्युच् अनुदात्तेतश्च हलादेः जुचङ्क्रम्य दन्द्रम्य सृगृधिज्वल शुचलशपतपदः क्रुधमुण्डार्थेभ्यश्च नयः सूददीपदीक्षश्च लशपतपदस्था भूवृषहनकमगमश्रुभ्य उकै जल्पभिक्षकुट्टलुण्ट वृङः शाकन् प्रजोरिनिः जृदृक्षि वृष्णीन्वां जृदृक्षिवृष्णीन्वमाव्यथाभ्यामपरिभू प्रसूभ्यश्च स्पृहि गृहि पतिदयि निद्रा तन्द्रा श्रद्धाभ्य आलुच दाधेट्सि शदसदो रुः सृगस्यदः मरच भञ्जभासमिदो घुरच विधिभिदिच्छिदेः कुरच इन्नश्जी सर्तिभ्यः क्वरप गत्वरश्च जागुरूकः यजजपदशायङः नमिकम्पि संयजस
कमहिंसदीपोरः नमि कम्पिस्म्यजस नमि कम्पिस्म्यजस कम्पहिंसदीपोरः सनाशंसभिक्ष उः विन्दुरिच्छुः क्याच्छन्दसि आदृगमहनजनः किकिनौ लिट्च स्वपितृशोर्नजिं स्रवन्ध्योरारुः भियः कृक्लुकनौ स्थेशभासपिशकसो वरच यश्च यङः भ्राजभासधुर्विद्युतोर्जीपृजुग्रावस्तुवः क्विप अन्येभ्योऽपि दृश्यते भुवः सन्यान्तरयोः विप्रसंभ्यो ड्वसंज्ञायां दः कर्मणिष्ट्रन् दाम्नीशसयुयुज स्तुतुदसिसि च मिह पतदश नः करणे हलसूकरयोः पुवः अर्तिलूधूसुखनसहचर इत्रः पुवः सन्न्यायां कर्तरि चर्षि देवतयोः ङीतः तः मतिबुद्धिपूजार्थेभ्यश्च कर्मणि दिवापुः सर्वसत्सु बहुलं मन्येष्वपि नन्वोष्यमिति भञ्जभासदः कर्मण्यष्टौ अन्यः कोऽपि वक्तुमिच्छति वा? साक्षात् तृतीयपादं प्रति गच्छामः। तृतीयपादे कोऽपि वक्तुमिच्छति वा? अभ्यासं कर्तुमिच्छति? राम राम राम। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः। उणादयो बहुलम् उणादयो बहुलम् भूतेऽपि दृश्यन्ते भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरा निपातयोर्लट् किं वृत्ते लिप्सायां लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लिङ्चोर्ध्वमौहूर्तिके तुमुन्वुलौ क्रियायां क्रियार्थायां भाववचनाश्च अङ्कर्मणि च लृट्शेषे च लृटः सद्वा अनद्यतने लुट् पदरुजविषस्पृशो घञ् सृस्थिरे भावे अकर्तरिचकारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इङश्च उपसर्गेरुवः
समियुद्रुदुवः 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 शिणीभुवोनुपसर्गे श्रीणीभुवोनुपसर्गे श्रीणीभुवोनुपसर्गे वौक्षुश्रुवः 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 अवोदोर्नियः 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 प्रेदृस्तुस्रुवः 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 निरभ्योः पूल्वोः निरभ्योः पूल्वोः निरभ्योः पूल्वोः उन्योर्ग्रह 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 कृधान्ये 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 यज्ञे समिस्तुवः यज्ञे समिस्तुवः यज्ञे समिस्तुवः प्रेस्त्र्यो यज्ञे प्रेस्त्रो यज्ञे प्रेस्त्रो यज्ञे रथनेवावशब्दे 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 तो नाम्नि च छन्दो नाम्नि च विधिग्रहः उदिग्रहः उदिग्रहः समिमुष्टौ समिमुष्टौ परिण्योर्नीनोर्द्युत आभ्रेषयोः परिण्योर्नीनोर्द्यूताभ्रेषयोः परिण्योर्नीनोर्द्यूताभ्रेषयोः परावनुपात्यय इणः परावनुपात्यय इणः युपयोष्येतेः पर्याये युपयोष्येतेः पर्याये हस्तादाने चेरस्तेये हस्तादाने चेरस्तेये निवासचितिशरीरोपसमाधानेष्वादेश्च कः निवासचितिशरीरोपसमाधानेष्वादेशकः निवासचितिशरीरोपसमाधानेष्वादेशकः सङ्घे चानौत्तराधर्ये सङ्घे चानौत्तराधर्ये कर्मव्यतिहारेण स्त्रियाम् कर्मव्यतिहारेण स्त्रियाम् अभिविधौ भाव इनुन् अभिविधौ भाव इनुन् आक्रोशेवन्योर्ग्रहः आक्रोशेवन्योर्ग्रहः प्रेलिप्सायाम् परौ यज्ञे नौवृधान्ये उदिश्रयति यौतिपूद्रुवः उदिश्रयति यौतिपूद्रुवः विभाषाणिरुप्लुवोः विभाषाणिरुप्लुवोः अवेग्रहो वर्षप्रतिबन्धे अवेग्रहो रेवणिजाम् रश्मौ च वृणोतेराच्छादने परौ भुवोऽवज्ञाने परौ भुवोऽवज्ञाने ये रच एरच ऋदोरप् ऋदोरप ग्रहवृदृनिश्चिगमश्च ग्रहवृदृनिश्चिगमश्च उपसर्गेदः उपसर्गेदः नौन च नौण च
यदजपोरनुपसर्गे यथजपोरनुपसर्गे यथजपोरनुपसर्गे पुनः सोर्वा स्वनः सोर्वा यमः समुपनिविशु च यमः समुपनिविशु च नौ गदनदपठस्वनः नौ गदनदपठस्वनः प्रणो वीणायाञ्च पर्णो वीणायाञ्च नित्यं पणः परिमाणे नित्यं पणः परिमाणे मदोनुपसर्गे मदोनुपसर्गे प्रमदसम्मदौ हर्षे प्रमदसम्मदौ हर्षे समुदो रजः पशुषु समुदो रजः पशुषु अक्षेषु ग्लहः अक्षेषु ग्लहः व्रजने सर्तेः प्रजने सर्तेः ह्वः सम्प्रसारणं चन्यभ्युपविशु वस्संप्रसारणं चन्यभ्युपविशु आङ्युद्धे आङ्युद्धे निपानमाहावः निपानमाहावः भावेनुपसर्गस्य भावेनुपसर्गस्य हनश्च वधः हनश्च वधः मूर्तौ घनः मूर्तौ घनः अन्तर्घनो देशे अन्तर्घनो देशे अगारैकदेशे प्रघणः प्रघाणश्च अगारैकदेशे प्रघणः प्रघाणश्च उद्घनोत्याधानम् उद्घनोत्याधानम् अपघनोऽङ्गम् अपघनोऽङ्गम् करणेयो विद्रुषु करणेयो विद्रुषु स्तम्भके च स्तम्भे कच परौघः उपघ्र आश्रये तत् तत्र वेब्सैट् मध्ये उपघ्र वा उपघ्न वा इति सम्यक् न दृश्यते वस्तुतः उपघ्न आश्रये नकारः उपघ्न आश्रये संगोद्घौ गुणप्रशंसयोः निघोनिमितम् द्वितः त्रिः द्वितोथुच यच याचयत विच्छप्रच्छरक्षोणम् यजयाचयत विच्छप्रच्छरक्षोणम् प्रथमं यज अस्ति अनन्तरं याच अस्ति चकारः यत विच्छ प्रच्छ रक्षोणम् ओके स्वपोनन् उपसर्गे घोः किः कर्मण्यधिकरणे च स्त्रियाङ्क्तिन् स्थागापापचो भावे मंत्रे विशेष पच मन विद भूवीरा उदात्तः
ऊति यूति जूति साति हेति कीर्तयश्च ऊति यूति जूति साति हेति कीर्तयश्च ऊति यूति जूति साति हेति कीर्तयश्च व्रजयजोर्भावे क्यप व्रजयजोर्भावे क्यप व्रजयजोर्भावे क्यप संज्ञायां समजनिषद निपत मनविद शीं भ्रियणः संज्ञायां समजनिषद निपत मनविदशुषिं भ्रीणः संज्ञायां समजनिषद निपत मनविदशुषिं भ्रीणः क्रियश्च क्रियश्च इच्छा धन्यवादाः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। लोकाः समस्ताः सुखिनो भवन्तु। सर्वेभ्यः नमस्काराः। राम राम राम। श्वः पुनः मिलामः, 5 वादने मिलामः। राम राम राम। राम राम राम, धन्यवादः।